सर्वेषां कृते मदीय नमस्कारान् निवेदयामि। अद्य वयं पूर्वं यत् दृष्टवन्तः तस्य पुनस्मारणं कृत्वा अग्रे अद्यतनपाठस्य आरम्भं कुर्मः। तत् पूर्वं कालिदासस्य एकाम् उक्तिम् उक्त्वा अहम् आरम्भं करोमि। काले खलु समारब्धाः फलं बध्नन्ति नीतयः। काले खलु समारब्धाः फलं बध्नन्ति नीतयः। उचित समये वयम् एकस्य कार्यस्य निमित्तं निश्चयं कुर्मः। उचितः कालः इति कारणेन तस्य निश्चयेन फलं भवत्येव। तत्र विफलता न भवति, सफलता एव भवति। वयम् इदानीम् उचितकाले बहिर्गन्तुम् अशक्ताः वयं। तस्मिन् सन्दर्भे अस्माकम् इष्टं कार्यं संस्कृतकार्यं तस्मिन् विषये वयं पठनं पाठनं कर्तुम् इच्छामः। सः निश्चयः अस्माभिः स्वीकृतः, काले स्वीकृतः इति कारणेन निश्चयेन तस्य फलं भवत्येव इति कालिदासस्य उक्तिम् अनुसृत्य वयं निरन्तरं यः निश्चयः अस्ति तं निश्चयं समये उचितसमये स्वीकुर्मः। इदानीं गतवर्गे उपमालङ्कारस्य लक्षणं दृष्टवन्तः। उपमा यत्र सादृश्यलक्ष्मीरुल्लसति द्वयोः इति। यत्र द्वयोः नाम उपमान उपमेययोः सादृश्यलक्ष्मीः उल्लसति तत्र उपमा नाम उपमालङ्कारः अस्ति इत्यर्थः। इदानीं यदा एतं लक्षणं पठितवन्तः इतोपि तस्य विवरणम् अवगच्छामः। तदा तस्य लक्षणस्य स्पष्टकल्पना भवति। अत्र यदा उपमालङ्कारः इति वदामः तत्र अंशचतुष्टयं भवति, विषयचतुष्टयं भवति। एकः अंशः उपमेयं, द्वितीयः अंशः उपमानं, तृतीयः अंशः सादृश्यं, चतुर्थः अंशः उपमावाचकम्। उपमेयं, उपमानं, सादृश्यम्, उपमावाचकम् इति अंशचतुष्टयं भवति उपमालङ्कारे। उपमेयं नाम किम्? यं विषयं प्रतिपादयितुं कविः इच्छति सः विषयः तं किम् इति वदामः? उपमेयम् इति वदामः। उपमानं नाम यं विषयं प्रतिपादयितुम् आगच्छति इच्छति तस्य स्पष्टतानिमित्तं सम्यक् अवगमयितुम् उदाहरणं ददाति। तदेव उपमानम् इति वदामः। द्वयोः उपमान उपमेययोः द्वयोः मध्ये सम्बन्धः अस्ति, समानता अस्ति,
तदा एव अवगमनं सरलं भवति, उचितं भवति। अतः उपमान उपमेययोः मध्ये सादृश्यं सम्यक् यदि भवति, वर्णितं भवति, तदा अर्थबोधः सरलः भवति। अतः उपमेयम् उपमानं द्वयोर्मध्ये विद्यमान सादृश्यम् इति। सदृशस्य भावः सादृश्यं, समानता, तुल्यता इति वदामः। तुल्यत्वं यदा भवति तदा एव वयम् अवगच्छामः। अतः सादृश्यम् अपेक्षितम् अस्ति। उपमेयम् इति एकः अंशः, द्वितीयः अंशः उपमानम् इति अंशः, तृतीयः अंशः द्वयोर्मध्ये विद्यमान सादृश्यम् इति अंशः, चतुर्थः अंशः अस्ति उपमावाचकम्। उपमावाचकं नाम उपमासूचकम्। अत्र उपमा अस्ति इति सूचयति। इदानीं वाहने गच्छामः, वयं वामभागे गन्तुम् इच्छामः, मार्गः अस्ति वामभागे। वामभागे यदा गन्तुम् इच्छामः, पृष्ठतः एकः दीपः अस्ति किल, तत् स्थापयामः। तदा पृष्ठतः ये आगच्छन्ति ते अवगच्छन्ति, ओ एतत् पूर्वतनवाहनं वामतः गच्छति। अतः दक्षिणतः गन्तुम् इच्छामः, तदा दक्षिणभागे विद्यमानदीप ज्वालयामः, इंडिकेटर इति वदामः किल। तदा दक्षिणभागे इंडिकेटर यदा स्थापयामः तर्हि वाहनं दक्षिणतः गच्छति इति। एवम् अत्र उपमा अस्ति इति सूचयितुम् उपमावाचकं भवति, नाम उपमासूचकं भवति। सामान्यं श्लोकेषु वाक्येषु पश्यामः, इव इति शब्दः, यथा तथा इति शब्दः। यथा तथा इव इति प्रयोगः अस्माकं सुपरिचितः प्रयोगः एव। यदा शिबिरं चालयामः, शिबिरे दशदिन संभाषण शिबिरे यथा तथा इति बिन्दुं पाठयामः। यथा गजः अस्ति तथा जलगजः अस्ति, यथा तालवृक्षः अस्ति तथा नारिकेलवृक्षः अस्ति। तत्र इतोपि स्पष्टता निमित्तं किं कुर्मः, यथा गजः स्थूलः अस्ति तथा जलगजः स्थूलः अस्ति, यथा तालवृक्षः उन्नतः अस्ति तथा नारिकेलवृक्षः उन्नतः अस्ति। अत्र गजः स्थूलः इति, गजः स्थूलः अस्ति, जलगजः स्थूलः अस्ति। इदानीं वयं गजेपि स्थूलत्वमस्ति एवं जलगजेपि स्थूलत्वमस्ति, द्वयं समानम् अस्ति। अतः सादृश्यम्, अत्र स्थूलत्वं सादृश्यम् अस्ति। तालवृक्षः उन्नतः अस्ति, यथा तालवृक्षः उन्नतः अस्ति तथा नारिकेलवृक्षः उन्नतः अस्ति इति वदामः। तत्र तालवृक्षः उन्नतः एवं नारिकेलवृक्षः उन्नतः, स्थानद्वयेपि औन्नत्यम् एव समानम् अस्ति। अतः सादृश्यम्, औन्नत्यं सादृश्यम् अस्ति। मैसूर पाक खादामः, जिलेबी खादामः, द्वयमपि मधुरमस्ति। कथं वाक्ये वदामः, यथा मैसूर पाक मधुरम् अस्ति तथा जिलेबी मधुरम् अस्ति।
पश्यतु मधुरम् एव तत्र सादृश्यम् अतः सादृश्यं नाम उपमान उपमेययोः मध्ये समान विषयः अस्ति तदेव समान धर्मः इत्यपि अन्य नाम अस्ति सादृश्यम् अथवा समान धर्मः साधारण धर्मः इति अतः सामान्य शिबिर चालने यद्यपि अत्र उपमालङ्कारः अस्ति सादृश्यम् अस्ति इति न वदामः तथापि वाक्यप्रयोगं कुर्मः यथा तथा एवमेव इव इति पाठ्यबिन्दुम् अपि पाठयामः सः बालकः गजः इव अस्ति बालकानां मध्ये परस्परम् एवं परिहासरूपेण सम्भाषणं कुर्वन्ति हे सः गजः इव अस्ति गजः इव स्थूलः अस्ति इति इव गजः इव इति शब्दप्रयोगं कुर्मः एषः उन्नतः अस्ति तालवृक्षः इव अस्ति नाम उन्नतः अस्ति अतः यथा तथा इति यथा प्रयोगः अस्ति तथा इव इति प्रयोगमपि वयं कुर्मः सम्भाषणशिबिरसन्दर्भे यदा किञ्चित् पत्राचारपाठनम् इत्यादिकं कुर्मः तत्रापि व्याकरणविषयेषु एतादृशवाक्यप्रयोगाः सन्त्येव इदानीम् एकम् उदाहरणं वदामि समासः इति पाठनसन्दर्भे वयम् एतं विषयं परिशीलयामः पाठयामः मेघश्यामः इति अस्ति मेघश्यामं पीतकौशेयवासुम् इति विष्णुसहस्रनामे अस्ति आगच्छति मेघश्यामः इति शब्दः समस्तपदम् अथवा समासः अस्ति मेघश्यामः इति तस्य समस्तपदस्य समासस्य विग्रहवाक्यं यदा कुर्मः तदा किं भवति मेघः इव श्यामः तत्र इव शब्दप्रयोगः अस्ति मेघः इव श्यामः एवम् अन्यम् उदाहरणमपि पश्यामः नरव्याघ्रः इति उदाहरणं समासे एव तस्य विग्रहवाक्यं किं नरः व्याघ्रः इव पश्यतु पूर्वं शिबिरे यथा तथा पाठितवन्तः इव शब्दप्रयोगं कृतवन्तः एवं समासे अपि इव शब्दस्य प्रयोगः अस्ति तत्सर्वम् उपमालङ्कारसम्बन्धविषयाः एव तत्र मेघश्यामः इति अस्ति किल कर्मधारयसमासः इति वदामः तत्र मेघः इव श्यामः इति अस्ति मेघः इति शब्दः उपमानशब्दः अस्ति तत् पूर्वम् अस्ति इति कारणेन उपमानपूर्वपदकर्मधारयः इति वदामः नरसिंहः इति उदाहरणे नरः सिंहः इव इति नरः नरव्याघ्रः इति पश्यामः नरः व्याघ्रः इव उदाहरणं कुत्र अस्ति प्रथम पूर्वपदे वा उत्तरपदे वा उत्तरपदे अस्ति अतः उपमान मेघश्यामः उपमान पूर्वपदकर्मधारयः नरसिंहः नरव्याघ्रः एतत् उपमान उत्तरपदकर्मधारयः अतः इव इति शब्देन अत्र उपमानम् अस्ति तत्र नरः अस्ति व्याघ्रः अस्ति यथा व्याघ्रः अस्ति तथा नरः अस्ति नरः यथा मेघः कृष्णवर्णः अस्ति श्यामः अस्ति तथा
श्यामः अस्ति इति वदामि। यथा तथा समान अर्थे इव, अतः सामान्यं यथा तथा अथवा इव शब्दप्रयोगः भवति तत्र उपमालङ्कारः भवति। अत्र उपमा अस्ति इति सूचना अस्ति। अन्यत्रापि समासे एतादृश उदाहरणम् आगच्छति। गजाननं भूतगणातिसेवितम् इति श्लोकः अस्ति। तत्र गजाननम् इति शब्दः अस्ति। तर्हि तस्य अर्थः कः? गज इति चेत् अर्थं वयं जानीमः, आननम् इति चेत् अर्थं जानीमः। गजाननम् इति समस्तपदम् अस्ति। तत्र गजाननम् इति चेत् अस्माकम् उद्देशः एकः गजः अस्ति, तस्य मुखं तदेव वयं वक्तुम् इच्छामः। तर्हि गजस्य आननम् इति वदामः, गजाननम्। किन्तु एकस्य मुखं गजस्य मुखमिव अस्ति। तर्हि सः नाम तत्र बहुव्रीहि समासः इति एकः समासः अस्ति। समासपाठने वयं पठितवन्तः स्युः। एकं तु अव्ययीभावसमासः, तत्पुरुषसमासः, द्वन्द्वसमासः, बहुव्रीहिसमासः इति समासविषये आरम्भे एव परिचयं वयं प्राप्नुमः किल। बहुव्रीहिसमासे एकः विशेषः अस्ति। किम् इति चेत् तस्य लक्षणं स्वरूपं किम्? अन्यपदार्थप्रधानः बहुव्रीहिः इति वदामः। नाम यदा विग्रहवाक्यं करोति तत्र विद्यमानानि पदानि न भवन्ति। सः विषयः अन्यत् पदं सूचयति, अतः अन्यत्र अस्ति मुख्यत्वम्। इदानीं गजाननम् इति वदामः, तद् गणेशं सूचयति, विनायकं सूचयति। विनायकः अस्ति, तस्य मुखं कथमस्ति? गजस्य आननम् इव आननं यस्य सः गजाननः इति भवति। बहुव्रीहिसमासः। यदा अर्थं बहुव्रीहिसमासे अर्थ अवगमनार्थं विग्रहवाक्यं यदा पश्यामः, यस्य आननं गजस्य आननम् इव अस्ति सः गजाननः। किन्तु श्लोके गजाननम् इति अस्ति, तत्र द्वितीया विभक्तिः एकवचनम्, अतः तं गजस्य आननम् इव आननं यस्य गजस्य आननम् इव आननं यस्य सः गजाननः। तम् इति चेत् द्वितीया विभक्ति इति सूचयितुं तत् शब्दप्रयोगं कुर्मः। तम् इति चेत् गजाननम्। गजस्य आननम् इति वदति षष्ठी तत्पुरुषसमासः भवति। गजाननम् इति बहुव्रीहि चेत् गजाननः इति प्रथमा एकवचनं, गजाननम् इति द्वितीया एकवचनं भवति। किमर्थं वदामि? अत्रापि इव शब्दप्रयोगः। अतः समासे अपि इव इति शब्दस्य प्रयोगः अस्त्येव। एतत् किमर्थं वदामि? यद्यपि उपमालङ्कारस्य लक्षणं वयं न जानीमः, तथापि संभाषणशिबिरद्वारा साक्षात् प्रयोगं वयं कुर्मः। समासपाठनसन्दर्भे अथवा पठनसन्दर्भे अपि वयं पठामः। इतोपि स्पष्ट अतः उपमालङ्कारः अपरिचितः अलङ्कारः न, किन्तु अलङ्कारशास्त्रदृष्ट्या वयं परिचयं न प्राप्तवन्तः, किन्तु इदानीं परिचयं वयं प्राप्नुमः। अतः परिचितः विषयः एव, किन्तु इतोपि शास्त्ररीत्या परिचयं प्राप्तुं वयम् इच्छामः।
वयम् उत्सुकाः अतः इदानीं तत्क्षणं स्वीकृत्य तत्र विद्यमान अंशचतुष्टयं स्वीकृत्य उदाहरणम् एकं पश्यामः तर्हि अस्माकं स्पष्टता भवति। अहम् आरम्भे एव उक्तवान् उपमालङ्कारः इति यदा वदामः तत्र अंशचतुष्टयं भवति। उपमेयम्, उपमानम्, सादृश्यम्, उपमावाचकम् इति। इदानीं गतवर्गे अहं भगवद्गीतातः एकं श्लोकम् उक्तवान्। उपमा अलङ्कारस्य उदाहरणश्लोकः इति। एकवारं पुनस्मारणं कृत्वा अलङ्कारस्य दृष्ट्या, लक्षणस्य दृष्ट्या अत्र विवरणं पश्यामः। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। इदानीं भगवान् श्रीकृष्णः आत्मविषये विवरणं कर्तुम् इच्छति। देही नाम आत्मा। आत्मा किं करोति इति सः वदति। पूर्वतन जीर्णानि शरीराणि त्यक्त्वा नूतनानि शरीराणि स्वीकरोति। देही जीर्णानि शरीराणि विहाय नाम त्यक्त्वा नवानि अन्यानि नवानि शरीराणि संयाति स्वीकरोति, गृह्णाति इति सः वदति। एतदेव उपमेयम्। देही जीर्णानि शरीराणि त्यक्त्वा नूतनानि शरीराणि स्वीकरोति इति वदति। यद्यपि अर्थम् अवगच्छामः, वाक्यस्य अर्थम् अवगच्छामः, किन्तु तात्पर्यं किम् इति इतोपि स्पष्टतया ज्ञातुं भगवान् किं करोति? प्रसिद्धं नित्यजीवने वयं पश्यामः तादृशं प्रसिद्धम् एकम् उदाहरणं वदति। नरः अस्ति, मनुष्यः अस्ति। मनुष्यः वस्त्राणि स्वीकरोति, धरति, उपयोगं करोति। मलिनानि भवन्ति, जीर्णानि भवन्ति उपयोगं कृत्वा। तर्हि सः किं करोति? सः नरः, सः मनुष्यः जीर्णानि वस्त्राणि त्यक्त्वा अनन्तरं किं करोति? नूतनानि स्वीकरोति। यथा नरः जीर्णानि वासांसि विहाय नाम त्यक्त्वा अपराणि नवानि वासांसि गृह्णाति स्वीकरोति, तथा देही आत्मा जीर्णानि शरीराणि त्यक्त्वा अन्यानि नवानि शरीराणि संयाति। अत्र देही इति उपमेयं। तस्य उदाहरणं कः? नरः। उपमानम् अस्ति। देही उपमेयं, नरः उपमानं। यथा तथा इति प्रयोगः कृतः, तदेव अत्र उपमा अस्ति इति सूचनम् अस्ति। अतः उपमावाचकम्। अस्तु, इदानीं देही इति उपमेयमस्ति, अनन्तरं नरः उपमानमस्ति। द्वयोः सादृश्यं किमस्ति? उपमेये
पुरातनं जीर्णं त्यक्त्वा नूतनं स्वीकरोति देही। एवम् उदाहरणमस्ति नरः। नरः अपि पुरातनं त्यक्त्वा नूतनं स्वीकरोति। देही पुरातनं शरीरं त्यक्त्वा नूतनं शरीरं स्वीकरोति। नरः पुरातनं वस्त्रं त्यक्त्वा नूतनं वस्त्रं स्वीकरोति। अतः त्यागः पुरातनत्यागः नूतनस्वीकारः इति समानता अस्ति। देही विषयेपि अस्ति, नरविषयेपि अस्ति। अतः तदेव सादृश्यम् इति वदामः। अतः अत्र देही इति उपमेयं, नरः इति उपमानं, जीर्णस्य त्यागः नूतनस्य स्वीकारः इति सादृश्यं यथा तथा इति उपमावाचकम्। अंशचतुष्टयमपि अस्ति किल। अतः अत्र कः अलङ्कारः अस्ति? उपमालङ्कारः अस्ति इति वयम् अवगच्छामः। इदानीं कालिदासग्रन्थेषु कालिदासस्य प्रयोगाः कीदृशाः सन्ति, कथं कालिदासः उपमालङ्कारस्य प्रयोगं कृतवान् अस्ति इति सविस्तरं पश्यामः। रघुवंशमहाकाव्ये प्रथमश्लोकः अस्ति। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अहं वन्दे, अहं नाम अत्र कालिदासः कविः। कविः प्रार्थनां करोति, नमस्कारपूर्वक मंगलाचरणं करोति। अत्र सामान्यं यदा वाक्यं पश्यामः, अहं जगतः पितरौ पार्वती परमेश्वर सम्पृक्तौ वागर्थौ इव सम्पृक्तौ। अहं जगतः पितरौ पार्वती परमेश्वरौ वागर्थौ इव सम्पृक्तौ वागर्थ प्रतिपत्तये वन्दे। इदानीम् अलङ्कारदृष्ट्या वयं पश्यामः। अत्र कालिदासस्य विषयः कः? कयोः वन्दनं कर्तुमिच्छति? पार्वती परमेश्वरौ इति। सः एव विषयः उपमेय विषयः अस्ति। उपमेयम् इति अस्ति। अस्तु, कीदृशौ पार्वती परमेश्वरौ? कथम् इति सः वदति। सम्पृक्तौ, संयुक्तौ इत्यर्थः। संयोगसहितौ पार्वती परमेश्वरौ सम्पृक्तौ। अहं सम्पृक्तौ पार्वती परमेश्वरौ वन्दे। सम्पृक्तौ इति चेत् कथम् इति स्पष्टता नास्ति। किञ्चित् सन्देहः आगच्छति। तस्य निवारणार्थमेव प्रसिद्धम् उदाहरणं ददामि। व्यवहारदृष्ट्या प्रसिद्धं यदस्ति तदेव उदाहरणरूपेण यच्छन्ति। तत्र सः एकं प्रसिद्धम् उदाहरणं ददाति। वागर्थौ इव उदाहरणं किल।
वागर्थौ इव संपृक्तौ पार्वती परमेश्वरौ वागर्थौ इव संपृक्तौ कथमिव संपृक्तौ वागर्थौ इव संपृक्तौ तत्र वागर्थौ इति समस्तपदमस्ति पार्वती परमेश्वरौ इति समस्तपदमस्ति वाक् च अर्थः च वागर्थौ पार्वती च परमेश्वरः च पार्वती परमेश्वरौ अत्र यथा वाक् च अर्थः च अन्योन्य आश्रयेण सम्यक् संयुक्तौ तथा पार्वती च परमेश्वरः च परस्परं संयुक्तौ अतः उपमेय विषयः कः पार्वती परमेश्वरौ तेषां विषये एव वक्तुम् इच्छति कालिदासः कीदृशौ संपृक्तौ पार्वती परमेश्वरौ संपृक्तौ किन्तु स्पष्टता नास्ति अस्पष्टतायाः निवारणार्थं स्पष्टम् एकम् उदाहरणं ददाति कथमिव संपृक्तौ वागर्थौ इव संपृक्तौ अत्र वागर्थौ इति उदाहरणमस्ति तदेव उपमानम् अत्र पार्वती परमेश्वरौ वागर्थौ उपमेयमस्ति उपमानमस्ति द्वयोर्मध्ये समानता सामान्यधर्मः कः सादृश्यं किं संपृक्तौ तदेव समानता सादृश्यमस्ति अस्तु अत्र उपमा अस्ति इति इव शब्दप्रयोगः अस्ति अतः इव शब्दः अत्र उपमा इति सूचयति अतः अस्मिन् श्लोके उपमालङ्कारः इति यदा वदामः तत्र अंशचतुष्टयम् इति उक्तवन्तः अंशचतुष्टयम् अपि अस्ति उपमेयं पार्वती परमेश्वरौ उपमानं वागर्थौ सादृश्यं संपृक्तौ उपमावाचकम् इव इति अंशचतुष्टयमपि अस्ति अतः अस्मिन् पद्ये अस्मिन् श्लोके कः अलङ्कारः विद्यते उपमालङ्कारः विद्यते इति वयम् अवगच्छामः अत्र अलङ्कारदृष्ट्या वयं ज्ञातवन्तः उपमालङ्कारे अंशचतुष्टयमपि अस्मिन् श्लोके अस्ति अतः उपमालङ्कारः अस्मिन् श्लोके अस्ति कालिदासः उपमालङ्कारस्य प्रयोगम् अत्र कृतवान् इति वयं ज्ञातवन्तः सामान्यतया कवयः यदा कवितां लिखन्ति केवलम् उपरितनदृष्ट्या अर्थं पश्यामः समीचीनमस्ति इति वदामः किन्तु इतोपि सूक्ष्मतया पश्यामः अत्र वयं कथम् अस्ति तस्य प्रतिभाशक्तिः कथम् अस्ति तस्य दृष्टिः कथम् अस्ति कवेः सामर्थ्यमस्ति प्रयोगसामर्थ्यमस्ति इति वयम् आस्वादनं कर्तुं शक्नुमः एकं विषयम् अत्र निवेदयितुम् इच्छामि पश्यतु उपमेये पार्वती परमेश्वरौ इति अस्ति पार्वती च परमेश्वरः च पार्वती परमेश्वरौ पार्वती इति शब्दः अनन्तरं पूर्वपदे पार्वती इति शब्दः उत्तरपदे परमेश्वर इति शब्दः पार्वती इति शब्दः पुल्लिङ्गे अस्ति पुल्लिङ्गे वा स्त्रीलिङ्गे अस्ति परमेश्वरः इति शब्दः पुल्लिङ्गे अस्ति पार्वती इति
स्त्रीलिंगम अनन्तरं परमेश्वर इति शब्दः पुल्लिंगम्। पश्यतु उदाहरणं दत्तवान् अस्ति वागर्थौ इति। तत्र वाक् इति शब्दः अर्थः इति शब्दः। वाक् शब्दः पुल्लिङ्गे अस्ति वा न? वाक् शब्दः स्त्रीलिङ्ग शब्दः, अतः स्त्रीलिङ्गे अस्ति। अर्थशब्दः पुल्लिङ्ग शब्दः, अतः उदाहरणे अपि समानक्रमेण उक्तवान् अस्ति। पार्वती स्त्रीलिङ्गं, तत्र वाक् स्त्रीलिङ्गं, परमेश्वरः पुल्लिङ्गम्, अर्थः पुल्लिङ्गम्। एवम् उदाहरण दानसमये अपि यथा पार्वती परमेश्वरौ अन्योन्यतया संयुक्तौ, एवं वाक् अर्थौ द्वयमपि अन्योन्यतया सम्पृक्तौ, पृथक्करणं साध्यं न। अतः सर्वथा सम्पृक्तौ पार्वती परमेश्वरौ। तदेव अर्धनारीश्वरः इति प्रसिद्धः अस्ति। अर्धभागं नारी नाम पार्वती, अर्धभागं नरः ईश्वरः, अतः अर्धनारीश्वरः। अर्धनारीश्वरस्वरूपेण यः अस्ति ईश्वरः पार्वती परमेश्वरौ, अस्य द्वयोः पार्वती सहितस्य ईश्वरस्य नमस्कारम् अहं करोमि। एवमेव शब्दः इति अस्ति, अर्थः अस्ति। यदि शब्द उच्चारणं वयं कुर्मः तत्रैव अर्थः अपि आगच्छति। अतः शब्दार्थौ, वागर्थौ नाम शब्दार्थौ, किन्तु शब्दार्थौ इति प्रयोगं न कृतवान् कालिदासः। नाम शब्दः इति शब्दः पुल्लिङ्गशब्दः, किन्तु अत्र पार्वती परमेश्वरौ, अतः वागर्थौ इति कृतवान्। अतः शब्द उच्चारणेन, उच्चारणसमये एव तस्य अर्थः अपि आगच्छति। अतः शब्द अर्थयोः परस्परबन्धः अस्ति, सम्बन्धः अस्ति, संयोगः अस्ति। अतः यथा वागर्थौ सम्पृक्तौ तथा पार्वती परमेश्वरौ सम्पृक्तौ। एवं कवीनां प्रयोगं पश्यामः, तदपि महाकवीनां प्रयोगं पश्यामः। एवं बहुविध सूक्ष्मार्थाः भवन्ति। कालक्रमेण समयानुसारं वयं तादृश दृष्ट्यापि विमर्शनं चिन्तनं कुर्मः। तत्र सामान्यतया कालिदासः शिवभक्तः, कारणं शाकुन्तलेपि शिवस्य विषये एव वदति, तत्रापि शिवस्य पार्वती परमेश्वर इति शिवस्य विषये वदति, अर्धनारीश्वरविषये। केचन वैयाकरणाः तेषां सामर्थ्यं प्रकटयन्ति। कथं पार्वती परमेश्वरौ इति प्रयोगः अस्ति किल, तस्य विग्रहवाक्ये तेषां पाण्डित्यं प्रदर्शयन्ति वैयाकरणाः। पार्वती च परमेश्वरः च पार्वती परमेश्वरौ। पूर्वम् अहम् उक्तवान्। इदानीम् अन्यरीत्यापि विग्रहवाक्यं कुर्वन्ति। पार्वतीपः च रमेश्वरः च पार्वतीप रमेश्वरौ। पार्वतीपः नाम पार्वती पाति इति, पार्वत्याः रक्षणं यः करोति सः नाम शिवः। रमायाः ईश्वरः रमेश्वरः नाम विष्णुः। अतः शिव विष्णु भेदः नास्ति, सर्वथा संयुक्तौ। पार्वतीप रमेश्वरौ संयुक्तौ। कथमिव? वागर्थौ इव, शब्द अर्थौ इव। एवं पार्वती परमेश्वरौ इति पदस्य
व्याकरणदृष्ट्या विग्रहदृष्ट्या यदा विवरणं कुर्वन्ति पार्वती परमेश्वरो पार्वती च परमेश्वरः च इति उचितः भवति, कारणं वागर्थो इति अस्ति। अन्यरीत्यापि विग्रहवाक्यं साध्यम् अस्ति, पार्वतीपः च परमेश्वरः च। एवमपि एषा भाषाक्रीडा अस्ति। यदि व्याकरणं जानीमः व्याकरणरीत्या क्रीडां कर्तुं शक्नुमः, अलङ्कारं जानीमः अलङ्काररीत्या क्रीडां कर्तुं शक्नुमः। एवं सर्वविधभाषाक्रीडाः भाषायाम् अस्ति एव, क्रीडाः सन्त्येव। वयं शास्त्रम् अपि पठामः, प्रयोगमपि कुर्मः, तस्मिन् सन्दर्भे वयम् आनन्दमपि अनुभवामः। एवम् अद्य कालिदासग्रन्थात् एकं श्लोकम् उद्धृत्य तत्र उपमा अस्ति इति वयं दृष्टवन्तः, अवगतवन्तः इति मन्ये। पुनः अग्रिमवर्गे अन्यानि पद्यानि पश्यामः। धन्यवादः।